प्रियांशः छात्राः व्याख्यानस्य प्रथमभागे मया धर्मस्य महत्त्वं द्वितीयभागे च धर्मलक्षणं प्रतिपादितम्। अधुना तृतीये भागे निष्कर्षः प्रस्तूयते। उपर्युक्तस्य धर्मस्य महत्त्वं प्रायशः सर्वैः स्वीकृतम्। अयं धर्मः समग्रस्य जगतः मूलाधारः भवति इत्यत्र नास्ति कश्चित् सन्देहलेशोपि। तदव्यतिरेकेण जगदिदं क्षणमपि स्थातुं नार्हति। धर्ममाधारीकृत्यस्मिन् संसारे सृष्टिः स्थितिः प्रलयादिकं च प्रचलति। तथा तैत्तिरीयारण्यके धर्मो विश्वस्य जगतः प्रतिष्ठा लोके धर्मिष्टं प्रजा उपजीवन्ति धर्मेन पापम् अपनुदन्ति धर्मे सर्वं प्रतिष्ठितं तस्मात् धर्मं परमं वदन्ति। एतस्मादारण्यकवचनात् धर्मस्यानिवार्यत्वं सिद्ध्यति। एष धर्मो नित्यः शाश्वतश्च भवति। यस्य प्रादुर्भावः सृष्टेः प्रारम्भादेव परिरक्ष्यते। अस्य प्रभावेनैव पुण्यबलं प्राप्य मनुष्यः मानवजीवनस्य प्रधानभूतं लक्ष्यं परमपदञ्च मोक्षं प्राप्तुं समर्थः इहलोके च अभ्युदयं प्राप्तुं समर्थः वर्तते। वस्तुतः ईशधर्मः सम्पूर्णसमाजस्य संरक्षणाय पालनाय च व्यवस्थापितानां नियमानां समूहः भवति येन मानवानां समूहः नियम्यते। यथा भारतवर्षस्य संचालनार्थं सम्यक् संचालनार्थं संविधानस्य निर्माणं विद्वद्भिः कृतं तं संविधानमनुसृत्य भारतवर्षस्य प्रशासनं चलति तथैव मानवसमाजस्य सम्यक् संचालनाय ऋषिभिः ये केचन नियमाः प्रतिपादिताः तेषां नियमानां समूहः धर्म इति। प्रत्येकस्य व्यक्तेः समाजस्य परिवारस्य राष्ट्रस्य च धर्मः वर्तते। तत्सञ्चालनाय निर्मितानां नियमानां पालनम्। अतः आधुनिके ऑक्सफोर्ड इति शब्दकोशे धर्मशब्दस्यार्थः कृतः द इंटरनल लॉ ऑफ द यूनिवर्स, अर्थात् ब्रह्मांडस्य आंतरिक नियमाः। अर्थात् यथा कस्यापि राष्ट्रस्य सम्यक् संचालनार्थं संविधानस्य निर्माणं भवति तथैव धर्मः मानवानां सम्यक् संचालनाय परिपालनाय च निर्मितः नियमानां समूहः। एतेषां नियमानाम् उपस्थितिर्भवति वेदे धर्मशास्त्रे सदाचारे च। एवं प्रकारेण धर्मः कर्मापराभिधानवाचकः सिद्ध्यति। तस्मात् शास्त्रप्रतिपादितानि सदाचारव्यवस्थितानि च कर्मान्येव धर्मः। तद्विपरीतं यत्किञ्चित् कथितं वा समाजे प्रचलितं वर्तते तत् सर्वं अधर्मरूपम्। अतः शास्त्रप्रतिपादितानां नियमानां
परिपालनम अस्माकं जीवनस्य उद्देश्यभूतं वर्तते। अस्माभिः शास्त्र प्रतिपादितानां नियमानां पालनं करणीयम्। प्रियांशः छात्राः, अद्यतनः अध्यापनस्य विषयः आसीत् धर्मस्वरूपम्। विषयोऽयम् अतीव महत्वपूर्णः, यतो हि अयं धर्मः समस्त विश्वस्य आधारभूतः। विषयेस्मिन् अतिसंक्षिप्त रूपेण मया निम्नांकितानां तथ्यानां विवेचनं कृतम्। प्रथमं धर्मशब्दस्य व्युत्पत्तिः मया प्रदर्शिता। तदनन्तरं धर्मशब्दस्य विविधशास्त्रेषु कीदृशः प्रयोगः कृतः, कस्मिन्नर्थे धर्मशब्दः प्रयुक्तः इति प्रतिपादितम्। पश्चात् धर्मस्य महत्त्वं मया प्रदर्शितम्। तत्र विविध धर्मशास्त्रकाराणां विदुषां च मतं मया उपस्थापितम्। तदनन्तरं धर्मस्य लक्षणं प्रतिपादितम्। वस्तुतः धर्मलक्षणविषये प्रायशः सर्वेषु एव शास्त्रेषु प्रतिपादितं वर्तते, अतः मया अतिसंक्षिप्तरूपेण प्रधानभूतानां लक्षणानां विवेचनं भवतां समक्षं कृतम्। मानवजीवने धर्मस्य का स्थितिः किं वा तस्य अनिवार्यत्वम् इत्यपि मया प्रतिपादितम्। अन्ते निष्कर्षः प्रदर्शितः। छात्राः, विषयमधिकृत्य अनेकाः जिज्ञासाः उत्पद्यन्ते, येषां समाधानं व्याख्याने एव वर्तते। भवद्भिः सावधानतया व्याख्यानस्य श्रवणं कृत्वा ताः जिज्ञासाः मया कर्तव्याः। प्रमुखाः जिज्ञासाः सन्ति, धर्मस्य का व्युत्पत्तिः। द्वितीया, धर्मशब्दस्य का व्युत्पत्तिः। तृतीया, त्रयः